श्रीगणेशाय नमः। अथ श्री आदित्यस्तोत्रम्। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहाराजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यन्ति शृण्वतः। ॐ आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः भगवस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः। दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः। हरेदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः। भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वान्दितिनन्दनः। ध्वान्ते भसिंहः सर्वात्मा लोकनेत्रो विकर्तनः। मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः। सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः। विवस्वानादिदेवश्च देवदेवो दिवाकरः। धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः। चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः। दुःखशोकापहर्ता च कमलाकर आत्मभुः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः। इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः। श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः। सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभो। सर्वदेवमयो देवः कृष्णः कामप्रदायकः। य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम्। सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः। पुत्रवान् धनवान् श्रीमान् जायते सनः संशयः। रविवारे पठेद्यस्तु नामान्येतानि भास्वतः। पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः। सद्यः सुखमवाप्नोति चायुर्दीर्घं च निरुज्जम। श्रीसूर्य उवाच शाम्ब शाम्ब महाबाहो शृणु मे कवचं शुभं। त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानामधिपो भवत्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतः। श्रीसूर्यो देवताच्चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम्। सूर्यो व्यान्नयन् द्वन्द्वमादित्यः करणयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विंशदाद्यं
पातु मे गुह्यदेशकम्। अक्षरोषो महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निशमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्यात् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम्। श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमन महाव्याधिविनाशन। त्रिसन्ध्यं यः पठेन्नित्यमरोगे बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत्सर्वं भवेत्तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमः। दूरादेव पलायन्ते तस्य संकीर्तनादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमः। रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठ। श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे। शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम्। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। आज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम्। सिद्धिर्न जायतेस्तस्य कल्पकोटिशतैरपि। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक्। पीडा च दुःसहा राजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यन्ति शृण्वतः। ॐ आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः। भगवस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः। दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः। विभावसुरवेदकर्ता वेदांगो वेदवाहनः। हरेदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः। पद्मिनी बोधको भानुर्भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः। जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः। भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः। जपाकुसुमशङ्काशो भास्वान्दितिनन्दनः। ध्वान्ते भसिंहः सर्वात्मा लोकनेत्रो विकर्तनः। मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः। सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः। विवस्वानादिदेवश्च देवदेवो दिवाकरः। धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः। चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः। दुःखशोकापहर्ता च कमलाकर आत्मभुः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः। इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः। श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः। सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभो।
सर्वदेवमयो देवः कृष्णः कामप्रदायकः। य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः। पुत्रवान् धनवान् श्रीमान् जायते सनः संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः। पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च निरुज्जम। श्रीसूर्य उवाच शाम्ब शाम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानां धिपो भवत्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम्। सूर्यो व्यान्नयन् द्वन्द्वमादित्यः करणयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोषो महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्यात् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठेन्नित्यमरोगे बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत्सर्वं भवेत्तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसः ब्रह्मराक्षसवेताला न दृष्टुमपि तं क्षमः दूरादेव पलायन्ते तस्य संकीर्तनादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमः रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठ श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम्। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् आज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम्। सिद्धिर्न जायतेस्तस्य कल्पकोटिशतैरपि नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यन्ति शृण्वतः। ॐ आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः भगवस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः।
दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरेदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वान्दितिनन्दनः ध्वान्ते भसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभो सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सनः संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च निरुज्जम। श्रीसूर्य उवाच शाम्ब शाम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठनात् धारणात् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतः श्रीसूर्यो देवताच्चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम् सूर्यो व्यान्नयन् द्वन्द्वमादित्यः करणयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोषो महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निशमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्यात् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं
त्रिसन्ध्यं यः पठेन्नित्यमरोगे बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत्सर्वं भवेत् तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमः। दूरादेव पलायन्ते तस्य संकीर्तनादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमः। रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठ। श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे। शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम्। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। आज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम्। सिद्धिर्न जायतेस्तस्य कल्पकोटिशतैरपि। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक्। पीडा च दुःसहा राजन् जायते सततं नृणाम्। पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यन्ति शृण्वतः। ॐ आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः। भगवस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः। दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः। विभावसुरवेदकर्ता वेदांगो वेदवाहनः। हरेदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः। पद्मिनी बोधको भानुर्भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः। जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः। भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः। जपाकुसुमशङ्काशो भास्वान्दितिनन्दनः। ध्वान्ते भसिंहः सर्वात्मा लोकनेत्रो विकर्तनः। मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः। सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः। विवस्वानादिदेवश्च देवदेवो दिवाकरः। धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः। चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः। दुःखशोकापहर्ता च कमलाकर आत्मभुः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः। इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः। श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः। सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभो। सर्वदेवमयो देवः कृष्णः कामप्रदायकः। य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम्। सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः। पुत्रवान् धनवान् श्रीमान् जायते सनः संशयः। रविवारे पठेद्यस्तु नामान्येतानि भास्वतः। पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः। सद्यः सुखमवाप्नोति चायुर्दीर्घं च निरुज्जम। श्रीसूर्य उवाच शाम्ब शाम्ब महाबाहो
शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम् यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतः श्रीसूर्यो देवताच्चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम् सूर्यो व्यान्नयन् द्वन्द्वमादित्यः करणयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोषो महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निशमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्यात् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठेन्नित्यमरोगे बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत्सर्वं भवेत्तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसः ब्रह्मराक्षसवेताला न दृष्टुमपि तं क्षमः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमः रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठ श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम् कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् आज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम् सिद्धिर्न जायतेस्तस्य कल्पकोटिशतैरपि नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुःसहा राजन् जायते सततं नृणाम् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यन्ति शृण्वतः ॐ आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः भगवस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरेदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो ग्रहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वान् दितिनन्दनः
ध्वान्ते भसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मवोः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभो सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सनः संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च निरुज्जम। श्रीसूर्य उवाच शाम्ब शाम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतः श्रीसूर्यो देवताच्चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम् सूर्यो व्यान्नयन् द्वन्द्वमादित्यः करणयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोषो महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निशमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्यात् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठेन्नित्यमरोगे बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत्सर्वं भवेत्तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमः रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठ
श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम् कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् आज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम् सिद्धिर्न जायतेस्तस्य कल्पकोटिशतैरपि